कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीमद्भागवत महापुराणं प्रथमस्कन्ध अथ सप्तदशोऽध्यायः। सूत उवाच तत्र गोमिथुनं राजा हन्यमानमनाथवदन्तहस्तं च वृषलं ददृशे विपलाञ्छनं वृषं दलालतबलं मिहन्तं विव्यतं वेपमानं पदैकेन क्षीणन्तं शूद्रताडितं गां च धर्मदुरां दीनां वृषं शूद्रपदाहतां विवत्सां शास्त्रवदनां क्षामां यवशमिच्छतिम् प्रपच्चरथमारूढः कार्तस्वर परिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः कष्टं मच्चरणे लोके बलादस्य बलान्वली नरदेवो शिवेशेन नटवत् कर्मणा द्विजः यस्त्वं कृष्णे गति दूरं सह गाण्डीवदनवनासोच्युष्य शोच्यान् रहसि प्रहरनवधमर्हसि त्वं वा मृणालधवलपातन्यूनपदाचरणवृषरूपेण किं कश्चित् देवो न परिहेदेन प्रजातु पौरवेन्द्राणां दुर्दण्डपरिरम्भिते भूतलेन पतन्त्यस्मिन् विना ते प्राणिनां शुचः मा शौरभेयानुष्ठो वेतु ते विशलार्मयम् मारुतिरं भद्रं ते खलानां महिषास्तरीयस्य राष्ट्रे प्रजा सर्वास्त्यस्यन्ते साधुसाधुवे तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञं परो धर्मो यार्तानामार्तिनिग्रह अत एनं वदिष्यामि भूतद्रुहमशत्वं कुवृषत्तव पादास्त्रिन् सौरभेय चतुष्पदा मां भुवं स्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं व साधूनां कृताङ्गशाम् आत्मं वैरूप्यकर्तारं पाधानां कीर्तिदूषणं जनेनागस्यं युञ्जन सर्वतोष्य च मद्भयं साधूनां भद्रमेव स्यात् साधुदमने कृते अनागस्वीयभूतेषु यागस्य कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षादमर्त्यस्यापि शाङ्गलं राज्ञो हि परमो धर्म स्वधर्मस्थानपालनं शासतोऽन्यथा शास्त्रमनः पद्युत्परानिह धर्म उवाच एतदव पाण्डवेयानां युक्तमार्ता वयं वचः येषां गुणगणैः कृष्णौ दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतस्य पुरुषः पुरुषं तं विजानीमो वाक्यभेदविमोहितः केचित् विकल्पवशः आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रत्यक्ष्याद् निर्देश्यादिति केष्वपि निश्चयः अत्रानुरूपं राजर्षि विमृशस्वमनीषया श्रुतौ वाच एवं धर्मो प्रवदितवती सम्राज्ञो सत्तमः समाहितेन मनसा विखेद परिचष्टं राजोवाच धर्मं प्रविश धर्मज्ञ धर्मो श्रीवृषरूपधृक् यदधर्मकृतस्थानं सूचकस्यापि तत् भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसो वचसश्चापि भूतानामिति निश्चयः तपः शौचं दया सत्यमिति पादाकृते कृताः अधर्मास्त्रैस्त्रयो भग्ना शयसङ्गमदैस्तवः इदानीं धर्मपादास्ते सत्यं निर्वर्तयेद्यतः तं जिगच्छत्यतरमूय मन्त्रितेनैति गलीयं च भूर् भगवता न्यासितोर्वरासति श्रीमत विस्तरफलन्यासे सर्वतः कृतकौस्तुका शोचत्य श्रुकला साध्वी दुर्गकेवोञ्जिताधुना अब्रह्मण्यान्यप्रव्याजा शूद्रा भोक्ष्यन्ति मामिति इति धर्मं महिं चैव सान्त्वयित्वा भारतनिषादं माददे खड्गं कलये धर्महेतवे तं जिगांशुमभिप्रेत्य विहाय नृपलाच्छनं तत्पादमूलं शिरसा समगादभय विभुलापृतं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावदे श्लोक्य आह चेदमसन्निव राजोवाच न ते गुणाकीश यशोधराणां बद्धाञ्जलिर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीयेतुमधर्मबन्धु त्वां वर्तमानं नरदेव देहि स्वनुप्रवृत्तो यमधर्मपूगः लोभोन्वितं चौर्यमनार्यमं मोचेष्टा च माया कलहश्च दम्भं न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मा वर्ते यत्र जन्ति यज्ञे यज्ञेश्वरं यज्ञवितानं विज्ञा यस्मिन् हरिर्भगवान् युज्यमान युज्यामूर्तिर्यजनांशं तनोति कामानमोगास्त्रिजङ्गमानामन्तर्बहिर्वायुषैर्वैशात्मा सूतोवाच परीक्षिते ममातिष्ठ सकलिर्जातविपथो तमोद्यतासिमादेहम् सीमाहेनं दण्डपाणिर्मोदितं कलिरुवाच यत्र क्वचन पश्यामि सार्वभौमतवाज्ञा लक्ष्ये ततस्त्रापि
त्वमातिषु सरासनं तन्मे धर्मपितां श्रेष्ठस्थानं निर्दिष्टमर्हसि यत्रैव नियतो वत्सा आतिष्ठंस्तेऽनुशासनं श्रुतो वाच अभ्यर्थस्तदा तस्मै स्थानानि कलयन्ति तौ द्यूतं पानं स्त्रियशूनां यत्राधर्मस्तत्रविधा पुनश्च याचमानाय च तद्रूपं मदात्प्रभुं ततो नृतं मदं कामं रजोवैरं च पञ्चमम् अमुनि पंचस्थानानि यधर्मप्रभुपकलि औत्तरेण दत्तानि निवशत्तन्निदेशकृत अथैतान्यशीवेत बुभूष पुरुष कुचित विशेषतो धर्मशीलो राजा लोकपतिर्विरोधस्य नष्टास्तिन् पादं तपसौचं दयामिति प्रतिसंदद आश्वास्य महिं च संवर्धयत स एतह्यध्यास्त आशनं पार्थिवोचितं पितामहेनो अन्यस्तं राज्यारण्यविवक्षिता आस्ते धुनासराजस्य कौरवेदस्योल्लसनगजा भय महाभागश्चकर प्रत्यभ्यत्सभा इत्थं भूतानुभावोऽयमभिमन्युषुतो नृपयस्य पालयतक्षोणिं यूयं सत्राय दीक्षिताः जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः।